हरि ओम नमः सभाभ्यः सभापतिभ्यश्च इदानीं भवतां समेषां छात्राणां अस्मिन् ज्योतिषशास्त्रस्य स्नातकोत्तरपाठ्यक्रमेस्मिन् समेषां सुस्वागतम् अत्र वर्तते। अयि भो मित्राणि, यथा भवन्तः जानन्ति यत् स्नातकोत्तरपाठ्यक्रमेस्मिन् तावत् ज्योतिषगणिते यत् पत्रं प्रथमं पत्रं निर्धारितं वर्तते तद् वर्तते ग्रहलाघवाख्यनामीयं ग्रन्थविशेषः। अत्र भवतां समक्षं तावत् ग्रहलाघवे आचार्यगणेशदैवज्ञेन बहवः विषयाः उद्घाटिताः, तत्तेषां समेषां सविधि सोदाहरणं वर्णनम् अपि कृतमस्ति। अङ्कगणितसाहाय्येन ज्याचापरहितं सर्वमपि सरलगिरा तावत् प्रतिपादितमस्ति। अस्य ग्रन्थस्य वैशिष्ट्यमिदं यत् अङ्कगणितमाध्यमेन सरलेन केवलं धन ऋण गुणन भाजन संस्कार चतुर्विध संस्कार ही एव समग्रस्यापि ग्रहानयन पद्धतेः वर्णनम् आचार्येण कृतमस्ति। जहाँ एकोनत्रिंशः पाठः वर्तते स वर्तते मासगणविमर्शः, अर्थात् मन्ये तावत् आचार्येण ग्रहणानन्तरं तावत् गणानां मासगणानां विमर्शः कीदृशः वर्तते, कश्च तावत् विषयः तत्र गृहीतव्यः, के विषयाः वर्णिताः सन्ति अस्मिन् प्रकरणे, अतः अद्य भवतां समक्षं तावत् स्फोटयामि यत् मासगणविमर्शे के विषयाः सन्ति, कथम् अस्माभिः मासगणाधिकारस्य अध्ययनं करणीयमिति। अयि भो मित्राणि, यदि अस्माभिः विचार्यते चेत् किं भवति, प्राथम्येन उद्देश्यानां परिचर्चा अवश्यमेव क्रियते। अतो अत्र भवतां समक्षं यानि उद्देश्यानि सन्ति अस्य पाठस्य तानि समुद्घाट्यन्ते। पश्यन्तु, मासगणज्ञाने दक्षता आगमिष्यति। कथम्? अस्य पाठस्य अध्ययनं येन केनापि क्रियते स दक्षो भविष्यति। कस्मिन् कर्मणि? मासगणज्ञाने। एवमेव मासगणस्य उपयोगितां तावत् प्रतिपादयितुं दक्षः भविष्यति, अर्थात् मासगणस्य उपयोगिता कीदृशी वर्तते, कथं वा अस्माभिः एतस्य ग्रहणं कर्तुं शक्यते, एतादृशाः बहवः विषयाः सन्ति। एवमेव ग्रहलाघवी मासगणस्य साधनं कर्तुं दक्षः भविष्यति, अर्थात् आचार्येण गणेशदैवज्ञेन ग्रहलाघवी नामके ग्रन्थे तावत् मासगणस्य संसाधनं कथं कृतमिति अत्र विशेषेण वर्णितं वर्तते। अन्यत् यद्वैशिष्ट्यं वर्तते तद् वर्तते यद् मासगणस्य वैशिष्ट्यपरिज्ञाने तावत् कुशलो भविष्यति। एतादृशानि सन्ति अस्माकं तावत् उद्देश्यानि, येषां परिपूर्तिः अत्र अस्य अस्य पाठस्य अध्ययनेन भवति इति। अयि भो मित्राणि, इदानीं यदि अस्माभिः विचार्यते मासगणस्य परिचयः, तर्हि पश्यन्तु किं भवति, ज्योतिषगणिते मासगणात् लघुक्रियया ग्रहणद्वयस्य साधनं क्रियते, अर्थात् एका प्रक्रिया वर्तते ग्रहणसंसाधनस्य, या बृहत्तरा वर्तते यथा सिद्धान्तग्रन्थेषु गृहीता वर्तते, छद्मछादकयोः ग्रासस्य सरस्य स्थित्यर्थविमर्धादिपदार्थानां साधनपूर्वकं ग्रहणानयनम् अस्माभिः कर्तुं शक्यते, क्रियते वा। अन्या या प्रक्रिया वर्तते सा वर्तते मासगणात् लघुक्रियया ग्रहणस्य संसाधनम्। अत्र यदि विचार्यते अस्य तावत् मासगणपदस्य को अभिप्रायः वर्तते, कस्य तावत् अस्य अर्थः कः वर्तते, तर्हि प्राप्यते अर्थात् मासानां यः समूहः वर्तते स एव मासगणः पदवाच्यो भवति इति, अर्थात् माससमूहः एव मासगणः इति। वस्तुस्थितिः किं भवति, रविचन्द्रग्रहणसाधनाय मासगणात् स्पष्टसूर्यः व्यग्वर्कतिथि ग्रहाणां बिम्बम् एवं च ग्रासादीनां संसाधनं सरलतया कर्तुं शक्यते भवति इति वा। एवमिव तदर्थमेव आचार्यगणेशदैवज्ञेन स्वकीयग्रहलाघवाख्यनामके यन्त्रे
मास गणाधिकारे सर्वमपि निरूपितं वर्तते। पश्यन्तु आचार्येण मास गणस्य उपयोगिता कीदृशी वर्णिता वर्तते, अग्रे पश्यन्तु यदि अस्माभिः विचार्यते चेत् किं भवति। वस्तुतः अथ मास गणात् सुलघु क्रियया ग्रहणाद्वय सिद्ध कृते अभिदधे स्फुट सूर्य विपात तिश्च बहुर एवमेव आचार्येण तावत् निर्दिष्टम् अस्ति। किमिति ग्रसनादि विशेष चमत्कृतये। अत्र यदि एतस्य अन्वयः क्रियते चेत् किं भवति, वस्तुतः विशेष चमत्कृतये लघु क्रियया मासगणाद् ग्रहणद्वय सिद्धि कृते स्फुट सूर्य विपात तिथीन बपुः ग्रसनादि च अभिदधे। एवम् एतस्य यदि शब्दार्थरूपेण व्याख्यानं मया क्रियते, व्याख्या च क्रियते चेत् किं भवति, पश्यन्तु अथ अर्थात् पूर्वार्धं यत् पूर्वार्धे यत् किमपि मया कथितम् उक्तं तत् तेनैव प्रकारेण अद्य कथनानन्तरं या युक्तिः वर्तते सा विशेष चमत्कृते अर्थात् अधिक चमत्कारार्थं ग्रहणद्वय सिद्धि कृते इत्यस्य अभिप्रायः कः भवति, अर्थात् सूर्यरविचन्द्रयोर्ग्रहणसाधनार्थं सुलघुक्रियया अर्थात् संक्षिप्त सरल प्रकारेण मासगणात् अर्थात् माससमूहात् स्फुट सूर्य विपात तिथीन पदेन किम् अवगम्यते तावत् स्पष्ट रवि विधु व्यगु तिथीन बपुः अर्थात् तेषां बिम्बं भवति ग्रसनादि अर्थात् ग्रासादिकं च पुनः प्रकारान्तरेण अभिदधे अर्थात् अहं वच्वीत् भावः। आचार्य गणेश दैवज्ञेन मास गणाधिकारे रविचन्द्रयोः क्षेपक ध्रुवयोः इदमेव निरूपितम् अस्ति। तत्र वर्तन्ते, पश्यन्तु तावत् के सन्ति, तावत् अस्माकं क्षेपकाः मास गणाधिकारे। तत्र मूलश्लोकः उपस्थापयामि तावत्। क्षेपो भाद्यः खं कृता भूदृशोर्के रुद्रा शैला नागचन्द्रा विपाते वृत्ते शून्यं वज्रणश्चन्द्रबाणा वाराद्ये द्वौ व्यङ्घ्रिनन्दाब्दयः स्यात्। एवं यदि विचार्यते चेत् भवति सूर्यस्य रास्यादि क्षेपकाः शून्यं चतुः एकविंशति परिमितं भवति, विपातस्य क्षेपकाः एकादश सप्त अष्टदश भवति, चन्द्रकेन्द्रस्य विक्षेपकः शून्यं चतुर्दश एकपञ्चाशत् भवति, तथा तिथ्यं विक्षेपकः द्वि अष्टचत्वारिंशत् पञ्चचत्वारिंशत् वारादिक्षेपका उक्तम्। इदानीं चक्रमाध्यमेन भवतां समक्षम् उपस्थापयामि। पश्यन्तु पूर्वं के तावत् सन्ति, अर्थात् अविधानं किमिति, नाम किमिति, एवं च तेषां क्षेपकाः कीदृशाः सन्ति। रवेः क्षेपकः शून्यं चतुः एकविंशति परिमितं, विपातस्य एकादश सप्त अष्टादश, चन्द्रकेन्द्रस्य तावत् क्षेपकः शून्यं चतुर्दश एकपञ्चादश परिमितं, तिथ्यम् अर्थात् द्वि अष्टचत्वारिंशत् पञ्चचत्वारिंशच्च क्षेपकाः वर्णिताः सन्ति। एतस्मिन्नेव उपक्रमे, यदि अस्मिन्नेव क्रमे अस्माभिः क्षेपकप्रसङ्गातिरिक्तं यः भवति ध्रुवकः भवति, वस्तुतः क्षेपकध्रुवकयोः निश्चितीकृत्य तद्वशादेव ग्रहाणां संसाधनं मासादिगणानां संसाधनं च आचार्येण निरूपितमस्ति। क्षेपकं विना ध्रुवकं विना वा ग्रहलाघवाख्ये नामके करणग्रन्थे न कस्यापि ग्रहस्य किमपि मानादिकान् ज्ञानम् अस्माभिः सारल्येन कर्तुं शक्यते। अतस्मादेव कारणात् तस्मिन् परिस्थितौ या स्थितिः आसीत् स तु क्षेपकत्वेन ध्रुवकत्वेन इति ध्रुवे एकस्य दिनविशेषस्य एका ध्रुवः ध्रुवकः निश्चयीकृतः, तद्वशादेव गुणन् भजन भजनादिक्रियया तेषां परिणामस्य अङ्कनमपि आचार्येण कृतमस्ति। अतः यदि एतस्य एतस्य यदि गणना अस्माभिः क्रियते चेत् पश्यन्तु अग्रे किं भवति। आचार्येण अत्र ध्रुवकाः तावत् पठिताः सन्ति मासाधिकारे, पश्यन्तु
भानुहो खम्भो खाब्धयोयम् ध्रुवः स्यात् शैलः क्वरका राशि पूर्वो व्यगोः स्यात् व्रतस्यांका भोरसाश्च तिथ्यो वाराद्यस्याक्षः खगास्तर्करामः। श्लोकेस्मिन् वस्तुतः सूर्यस्य राश्यादि ध्रुवकः निश्चयीकृतः। तत् किं वर्तते? शून्यम् एकं चत्वारिंशत् एवमेव व्यगोः सप्त एकं द्वादश परिमितं। चलकेन्द्रस्य ध्रुवाङ्कः कः भवति? नवति एकं षड् परिमितम्। एवमेव तावन् तिथौ बाराधिकाः ध्रुवकः किं सन्ति? पञ्च नव षड् त्रिंशत् इति उक्तमस्ति। इदानीं भवतां समक्षं स्पष्टावगमनार्थम् अर्थात् यत्किमपि श्लोके आचार्येण उक्तं तस्य चक्रमाध्यमेन सारल्येन साररूपेण च यत्किमपि तावत् रेखाचित्रं वर्तते तत् भवतां समक्षं दृश्यते। पश्यन्तु अत्र सूर्यस्य ध्रुवकः के सन्ति, व्यगोः किं वर्तते, चन्द्रकेन्द्रस्य किमिति, तिथौ अर्थात् तेथ्यां वा कथं कर्तुं शक्यते, एते सर्वेपि भवतां समक्षं तावत् दृश्यन्ते। इदानीं मासगणात् सूर्यविपातयोः साधनं यदि अस्माभिः क्रियते यत् मासबलेनैव यथा मासगणः निश्चयीकृतः तद्वशात् रवि तावत् विपातयोः संसाधनं कथं कर्तुं शक्यते इत्यस्मिन् प्रसङ्गे उक्तं। पश्यन्तु मासौघतो द्विगुणितान् नगषड्भिराप्तो राश्यादिना रहितमासगणो रविः स्यात् मासा गृहाणि विनिज त्रिलवाश्च तेंसा मासाङ्घ्रितुल्यकलिकः स्यूरयं विपातः। अत्र यदि अस्य अन्वयः क्रियते चेत् पश्यन्तु द्विगुणितात् मासौघतः तत्र नगषड्भिर् आप्तरस्यादिना रहितमासगणः रविः स्यात् ते मासः गृहाणि विनिज त्रिलवः अंशः मासाङ्घ्रितुल्यकलिकाः अयं विपातो भवतीति। अयि भो मित्राणि, एतस्य यदि व्याख्यानम् उपस्थाप्यते, एतस्य शब्दगतव्याख्या वा क्रियते चेत् पश्यन्तु द्विगुणितात् मासौघतः अर्थात् मासगणात् द्विगुणितात् अर्थात् द्विगुणिते सति नगषड्भिराप्तरस्यादिना अर्थात् सप्तषष्टिभक्तिलब्धगृहादिना रहितमासगणः अर्थात् उणितो माससमूहः रविः अर्थात् सूर्यः ते के अर्थात् ये केऽपि उक्ताः मासादयः ते माससङ्ख्याः तेषां माससङ्ख्या गृहाणि अर्थात् गृहस्य पर्यायभूतो भवति के राशिः वस्तुतः राशेः एव गृहपदवाच्यो भवति इति। विनिजत्रिलवा अर्थात् स्वत्रियंश मासरहिता अंशाः मासाङ्घ्रितुल्यकलिकाः मासचतुर्थांशतुल्याः कलः अयम् असौ विपातः भवति इति। अयि भो मित्राणि, इदानीम् उदाहरणस्य प्रदर्शनं मया क्रियते चेत् पश्यन्तु उदाहरणेऽस्मिन् किं किं तु वर्णितं वर्तते अर्थात् यत् तावत् सम्मत् प्रचलति तावत् कः द्वि शून्य त्रि द्वयम् इति स कः एक अष्ट नव अष्ट परिमितम् आश्विनशुक्लपूर्णिमायां भृगुवासरः तत्र वासरी मासगणः यः निर्मितं वस्तुतः निर्मितमस्ति पूर्वोक्तपाठानुसारेण अहर्गणानयनेन मासगणानाम् आनयनं यथा सा ग्रन्थेषु उपपादितं वर्तते यथा आचार्येण वर्णितं वर्तते तद्धिया भवतां समक्षम् उपस्थाप्यते। पश्यन्तु स मध्यतः तावत् यथा उक्तम् आचार्येण या प्रक्रिया गृहीता अहर्गणानयनस्य देवधीन्द्रोनितसकैसहृतफलं स्यात् चक्राख्यं रविहत शेषकं च युक्तम् इत्यादिपदेन तया एव रीत्या गतमासस्य संसाधनं पुनश्च तद्वशादेव मासगणस्य संसाधनम् अर्थात् सप्ततिमासगणः भवति इति अत्र उदाहरणे भवतां समक्षं दृश्यते। इदमेव आगतं वर्तते मासगणात् सूर्यस्य साधनप्रसङ्गे तावत् पूर्वोक्तश्लोकानुसारेण मासगणस्य द्विगुणितं तदा चत्वारिंशत् अधिक एकशतं भवति। इमे सप्तषष्टिसङ्ख्यकेन विभक्तेन लब्धि द्वि पञ्च द्वाविंशति द्वात्रिंशत् प्राप्यते। इमां सङ्ख्यां मासगणान्त मासगणान् विशोधनेन किं भवति तावत् पश्यन्तु एतस्य स्वरूपं भवतां समक्षं दृश्यते सप्तषष्टि चतुर्विंशति
सप्तत्रिंशत् सप्तत्रिंशत् परिमितम् एव आगच्छति। अर्थात राश्यादि सूर्यः वृश्चिक राशौ चतुर्विंशति अंशे सप्तत्रिंशत् कलायां सप्तत्रिंशत् विकलायां वा भवति इति। सूर्यस्य ध्रुवकः यदि शून्यम् एकं चत्वारिंशत् चक्रसङ्ख्ययेन गुणितं द्वि अष्टविंशति फलं प्राप्तम्। इमां संख्यां सूर्यस्य विशोधनेन क्षेपकः यः भवति तस्य क्षेपकस्य संयोजनेन किं भवति चक्रगुणितध्रुवकः गृहीतव्यः। तद्वशादेव क्षेपकः यदि संयोज्यते चेत् पर्वान्तकालिका स्पष्टसूर्यः कः भवति पञ्च विंशति अष्टत्रिंशत् सप्तत्रिंशत् परिमितेमेव भवति। इदानीं यदि विपात संसाधनम् अस्माभिः क्रियते चेत् पश्यन्तु वस्तुतः मासगणः सप्तति राशि मासगणस्य तृतीयांशः भवति एवम् एतस्य तावत् यदि आनयनं क्रियते ततो विशोध्यते कः मासतृतीयः मासगणस्य तृतीयांशः मासगणात् तर्हि अंशादिफलं भवतां समक्षं दृश्यते। मासगणस्य चतुर्थांशः कलादेयः भवति कियत् मानपरिमितं भवति भवतां समक्षं दृश्यते। अर्थात राश्यादि विपातः अत्रैव जातः किं मीनराशे षोडशांशे सप्तपञ्चाशत् कलायां त्रिंशत् विकलायाम् एव जायते। पूर्वसाधितविपाते चक्रगुणितध्रुवकः एवं च क्षेपकः युक्तेन किं भवति यथा ध्रुवकस्य क्षेपकस्य संयोजनेन इदं किं भवति पश्यन्तु स्पष्टविपातः आगच्छति। अयमेव मासगणान् वृत्तवारादिसाधनं ध्रुवक्षेपकयोः संसकारः पाक्षिकं चलनम् अर्धवार्षिकं चालनम् इष्टतिथीनां संसाधनम् इष्टतिथिवतात् स्पष्टतिथे संसाधनं रविचन्द्रयोर्मन्दफलं हारसाधनं रविव्यगुस्पष्टीकरणं रविभूभाबिम्बसाधनं ग्रहणसम्भवासम्भवपरिज्ञानं ग्रासमानं स्थूलग्रासमानं परवेशानयनं तथा च सूर्याचन्द्रादिसाधनं सारलेन तत्र क्रियन्ते कर्तुं शक्यन्ते वा। इदानीं व्रतभारादिसाधकं कथं कर्तुं शक्यते कथं च शास्त्रेषु अङ्गीकृतं वर्तते तद्वशादुच्यते स्वाद्र्यंशकेन रहितामनुतष्टमासा व्रतं गणाभ्रकुलवाढयलवं गृहादि स्वर्धान्वितादिनमुखं मनुतष्टमासा मासौ गतो दशगुणाद् भगुणाप्तियुक्तम्। एवम् आचार्येण अत्र निर्दिष्टमस्ति व्रतभारादिसाधनों को प्रसङ्गे। अयभो मित्राणि अत्र यदि एतस्य अन्वयः दृश्यते चेत् पश्यन्तु स्वाद्र्यंशकेन रहितः मनुतष्टमासा गृहादि गणाभ्रकुलवाढ्यं व्रतम् अर्थात् स्वार्धान्वितः मनुतष्टमासः मासौ गतः भगुणाप्तियुक्तं दिनमुखं भवति इति। अत्र यदि व्याख्यायितस्य क्रियते चेत् पश्यन्तु स्वाद्र्यंशकेन अर्थात् स्वसप्तमांशेन रहितः वा मनुतष्टमासः चतुर्दशभाजितमाससङ्ख्याः गृहादि अर्थात् राशिादिकं मानं गणाभ्रकुलवाढ्यं माससमूहस्य दशमांशैः रहितं व्रतमिति चन्द्रकेन्द्रं भवति स्वार्धान्वितः निजार्धसहिताः मनुतष्टमासः चतुर्दशभक्तमासः दशगुणात् मासौ गतः अर्थात् मात्समूहात् भगुणाप्तियुक्तम् अर्थात् सप्तविंशत्युत्तरशतत्रयभक्तलब्धिसहितं दिनमुखं दिनादिकं दिनक्षेपः भवति इति भावः। अयभो मित्राणि इदानीं यदि एतस्य उदाहरणम् अस्माभिः दृश्यते चेत् पश्यन्तु व्रतसाधनप्रसङ्गे आचार्येण किमुक्तं मासगणः सप्तति संख्यां चतुर्दशसङ्ख्यकेन विभक्ते सति लब्धिः पञ्चपरिमितं भवति शेषं शून्यं भवति प्राप्तं जातः शून्य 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 मासगणः सप्ततिसङ्ख्यां दशसङ्ख्यकेन विभक्तं लब्धिः सप्त अंशादिमानं राश्यादिसङ्ख्यां योजनेन राश्यादिवृत्तं भवति शून्यं सप्त शून्य शून्य परिमितं व्रतस्य ध्रुवा नव एक षड् शून्य परिमितं भवति चक्रसङ्ख्यकेन तावत् गुणितं गुणनफलस्य तावत् मानं सङ्ख्यां योजिते सति अस्यां सङ्ख्यायां व्रतस्य क्षेपकं योजनेन च व्रतस्य यद् मानं भवति एकादश षड् सप्तपञ्चाशत् शून्यपरिमितम् एव आगच्छति।
अत्रैव यदि वारादि साधनम् अस्माभिः क्रियते वाराणां तर्हि किं भवति मासगणः सप्तति संख्यां चतुर्दश विभक्तेन शेषं शून्यं संख्या अस्य अर्धं शून्यं योजितेन शून्यं भवति मासगणः सप्तति यद् भवति तस्य यदि दशगुणितं तस्य गुणितं मानं गृह्यते चेत् किं भवति त्रिद्विसप्त परिमितं संख्यकेन विभक्ते सति लब्धिः दिनादि पूर्वशासित शून्य संख्यां योजितः तेन दिनादि जातम् अस्यां वारादिः ध्रुवः संख्यायाः चक्र संख्यां संख्येन गुणितेन गुणनफलं तथा च क्षेपक संख्यां योजितेन तद् स्पष्ट वारादिः भवति इति अयभो मित्राणि अत्र बहूनि एतादृशानि स्थलानि सन्ति येषां तावत् स्पष्टतया गणितरीत्या वा ज्ञानम् अस्माभिः सारल्येन कर्तुं शक्यते अत्रापि भवद्भिः अवश्यमेव करणीयमिति अत्र अस्मिन् पाठे तावत् बहूनि पारिभाषिकपदानि अपि सन्ति यथा मासगणः मासानां समूहो मासगणः विपातः गोलीयदृष्ट्या विमण्डलस्य क्रान्तवृत्ते सम्पातः विपातः उच्यते एवं तिथिः अर्थात् रविचन्द्रयोः द्वादश अंशात्मकं गत्यन्तरं नाम तिथिः एवं खग्रासः अर्थात् सूर्याचन्द्रमसोर्ग्रहणस्य मुख्या भेदोऽस्ति छाद्यबिम्बमानाद् अधिके च ग्रासे खग्रासग्रहणं भवति इति सिध्यति अयभो मित्राणि इदानीम् अग्रे यदि अस्माभिः विचार्यते चेत् किं भवति अग्रे पदं वर्तते तद् वर्तते ग्रहणम् अर्थात् गृह्यते अनेन इति ग्रहणं यदा ग्राहको कृतं किमपि ग्राह्यं वस्तु ग्रहणाति तदा ग्रहणम् इति उपपद्यते अत्र एतादृशानि बहूनि पारिभाषिकपदानि सन्ति येषां ज्ञानम् अस्य अध्ययनस्य प्राक् एव अस्माभिः अवश्यमेव करणीयम् इति इदानीं पाठस्यास्य यः सारभूतः तत्त्वं वर्तते सारभूतात्मकं तत्त्वं वर्तते सारांशिका च वर्तते यदि तस्य अध्ययनं क्रियते चेत् किं भवति मासगणात् लघुक्रियया ग्रहणाद्वयं साधनं भवति मासगणस्य शाब्दिको अर्थो भवति माससमूहः रविचन्द्रग्रहणसाधनाय मासगणात् स्पष्टसूर्यः व्यग्वर्कतिथिः बिम्बम् एवं च ग्रासादिसाधनं सरलतया कर्तुं शक्यते मासगणात् व्रतवारादिसाधनं ध्रुवक्षेपयोः संस्कारः पाक्षिकं चालनम् अर्धवार्षिकं चालनम् इष्टतिथिसाधनं स्पष्टतिथिसाधनं रविचन्द्रयोर्मन्दफलं हारसाधनं रवि व्यगुस्पष्टकरणं रविभूभाबिम्बसाधनं ग्रहणसम्भवासम्भवज्ञानं ग्रासमानं स्थूलग्रासमानं पर्वेशानयनं सूर्यचन्द्रादिसाधनं च प्रामुख्येन कृतमस्ति अत्रैव मासगणात् मुख्यत्वे ग्रहणद्वयं सञ्जायते रविचन्द्रयोर्ग्रहणम् अस्मिन् साधनेऽपि निपुणो भविष्यति अत्र एतादृशी प्रक्रिया अपि प्रतिपादिता वर्तते अतोऽस्मादेव कारणात् अस्माभिः अस्य पाठस्य अध्ययनम् अवश्यमेव करणीयम् अत्रैव मया विरम्यते जयतु भारतं जयतु संस्कृतम्